चित्सभानायकम् वन्दे चिन्ताधिकफलप्रदम्। अपर्णास्वर्णकुम्भाभ कुचाश्लिष्टकळेबरम् विराट् हृदय पद्मस्थ त्रिकोणे शिवया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु। श्रुतिस्तम्भान्तरे चक्रयुगे गिरिजया सह स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु। शिवकामी कुचाम्भोज सव्यभागपरिष्कृतः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु। करस्थडमरुध्वान परिष्कृतरवागमः स यो मे कुरुते लास्यम् अष्टलक्ष्मीः प्रयच्छतु। नारद ब्रह्म।